ओम ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वशत्कारः स्वरात्मिका सुधा त्वं नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयै तद्धार्यते विश्वम् त्वयै तश्रुज्यते जगत त्वयै तत्पानियते देवी त्वमस्यन्ते च सर्वदा विstrstrष्ठं सृष्टि रूपात्वं स्थिति च पालने तदा संहृति जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिहि महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वम च सर्वस्य गुणत्रय विभाविनी कालरात्रिन महारాత్రిहि मोहरात्रिश्च दारुणां त्वं श्री त्वमेश्वरी त्वं श्रीहि त्वं बुद्धर्बोधलक्षणा लत्ता पुष्टिस्तधा दृष्टिहि त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गजिनी, चक्रिणी तथा शंखिनी चापिनी बाण भुषुंडी सौम्यतरा शेष शम्येभ्यस्वती सुंदरी परापराण परमा परमेश्वरी, यंचि क्वचि वस्तु सदसदिमे तस्य सर्वस्य या शक्तिः सात्वं किं स्तुयेसे मया ययात्वया जगत सृष्टा जगत पात्यति यो जगत् सोपि निद्रावशं नीतः कस्स्वां स्तोतुमि हेश्वरः विष्णुस्य शरीरग्रहणं अहमीशानयैव च कारितास्ते यतो त्स्वां कखस्तोतुं शक्तिमान भवेत् सात्वमित्थं मिथं प्रभावैहि स्वैरुदारैर् देवी संस्तुतां मोहयैतो दुरादर्शा वसुरो मधुकैटभोम प्रमोदं च जगत स्वामी नियतामच्छुतोलघो बोधस्य क्रियातामस्य हन्तुमेतौ तो महासुरौ